पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये स्वाहा तस्माद्यज्ञात् सर्वहुतः संवृतं वृषदाज्यं पशुगुस्तागुश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये स्वाहा तस्माद्यज्ञात् सर्वहुतः ऋचस्सामानि जग्निरे छन्दागुंसि जग्निरे तस्मात् यजुस्तस्मादजायत स्वाहा तस्मादश्वा अजायन्त एके चोभयादतः गावो हजग्निरे तस्मात् तस्माज्जाता अजावय स्वाहा यत्पुरुषं व्यधदुः कतिदा व्यकल्पयन् मुखं किमस्य कौ बाहु कावूरूपादा उच्येते स्वाहा ब्राह्मणस्य मुखमासीत् बाहुराजन्यकृतः ऊरू तदस्य यद्वैश्यः पद्भ्यागं शूद्रो अजायत स्वाहा चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत स्वाहा।